നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रप्रधानमन्त्रिणः श्री नरेन्द्रमोदी महोदयस्य विदेशयात्रायाः व्ययानि राज्यसभायां विदेशमन्त्रकार्यालयेन स्पष्टीकृतानि सन्ति। एकविंशत्यधिक-द्विसहस्रतमवर्षात् प्रभृति इतपर्यन्तं विदेशराष्ट्राणां पर्यटनार्थम् आहत्य 57,500 कोटि रूप्यकाणि व्ययीकृतानि सन्ति। विपक्ष संसत् सदस्यानां श्री संजय सिंह, श्री शिवदास प्रभृतीनाम् एतत् विषयपृच्छासमये एव विदेशमन्त्रकार्यालयः एतं वृत्तान्तं विज्ञापयति स्म। अस्मिन् वर्षे च विदेशपर्यटनार्थं 5-7 कोटि रूप्यकाणि एव व्ययीकृतानि। नॉर्वे राष्ट्र सन्दर्शनार्थं 17 कोटि रूप्यकाणां व्ययमेव अजायत। अस्मिन् वर्षे च प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः 13 राष्ट्रेषु स्वस्य पर्यटनं पूर्तीकृतः अस्ति। भारतराष्ट्रस्य विदेशसम्बन्धान् नयतन्त्रबन्धान् च दृढीकर्तुम् उपकारप्रदं भवति अस्य पर्यटनमिति सर्वकारः प्रास्थौत्। केरलराज्ये नदीनां जलसम्भरणीनां च निक्षिप्तानि मलानि मालिन्यानि च सत्वरं निर्मार्जनं कर्तुं पद्धतिः आविष्कृत्य केरल सर्वकारः राज्यस्व जलविभागौ मिलित्वा एव एषा पद्धतिः विभावनं करोति इति मुख्यमन्त्री श्री वी.डी. सतीशन् महोदयः 18-2000 महाप्रलयादारभ्य नद्याः जलसम्भरण्याश्च मलपूरितानि भवन्ति। अतः एव वर्षकाले नद्यः जलसम्भरण्यश्च जलोपप्लवैः कूलं कषन्ति। मलानां सिगदानां च निर्मार्जनात् परं 50% समस्यायाः परिहारः एव सम्भवतीति च विदग्धाः अभिप्रयन्ति। धन्यवादः।